सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवतमहापुराणं दशमस्कन्धः अथ सप्तदशोऽध्यायः। राजोवाच नागालयं रमणकं कस्मात् तत्याज काळियः कृतं किं वा सुपर्णस्य तेनैकेनासमञ्जसं। श्रीशुक उवाच उपहार्यै सर्पजनैः मासि मासीह यो बलिः वानस्पत्यो महाभागो नागानां प्राङ्निरूपितः स्वं स्वं भागं प्रयच्छन्ति नागाः पर्वणि पर्वणि गोपीतायात्मनः सर्वे सुपर्णाय महात्मने विषवीर्यमधाविष्टः काद्रवेयस्तु काळियः कदर्ति कृत्य गरुडं स्वयं तं बुभुजे बलिं तच्छ्रुत्वा कुपितो राजन् भगवान् भगवत्प्रियः विजिगांसुर्महावेगः काळियं समुपाद्रवत् तमापतन्तं तरसा विषायुधः प्रत्यव्ययाद् उच्चरितनैकमस्तकः तद्भिः सुपर्णं यदशदधायुधः करालजिह्वोच्छ्वासितोऽग्रलोचनः तं तार्क्ष्यपुत्रस्य निरस्य मन्युमान् प्रचण्डवेगो मधुसूदनासनः पक्षेन सव्येन हिरण्यरोचिषा जगानकतृसुतमुग्रविक्रमः सुपर्णपक्षाभिहतः कालियो देवविह्वलः ह्रदं विवेश कालिन्द्याः तदगम्यं दुरासदं तत्रैकदा जलरचं गरुडो भक्ष्यमीप्सितं निवारितः सौभरिणा प्रसह्य क्षुदितो हरते मीनान् सुदुःखितान् दृष्ट्वा दीनान् मीनपतौ हते कृपया सौभरिः प्राह तत्रत्य क्षेममाचरन् अत्र प्रविश्य गरुडो यदि मत्स्यान् सघाधति सद्यः प्राणैर्वियुज्येत सत्यम् एतद्ब्रवीम्यहं तं काळियः परं वेद नान्यः कश्चन लेलिहः अवात्सेत् गरुडाद् भीतः कृष्णेन च विवासितः कृष्णं ह्रदाद् विनिष्क्रान्तं दिव्यसृगन्धवाससं महामणिघनाकीर्णं जाम्बूनदपरिष्कृतम् उपलभ्योत्थिता सर्वे लब्धप्राणा वासवः प्रमोदनिभृतात्मानो गोपाः प्रीत्याभिरेभिरे यशोधारोहिणी नन्दो गोप्यो गोपाश्च कौरव कृष्णं समेत्य लब्धेहाः आसन् लब्धमनोरथाः रामश्चाच्युतमालिङ्ग्य जहासास्यानुभाववित् नगा गावो वृषा वत्साः लेभिरे परमामुदं नन्दं विप्रा समागत्य गुरवः सकलत्रकाः ऊचुस्ते काळियग्रस्तो दिष्ट्या मुक्तस्तवात्मजः देहि दानं द्विजातीनां कृष्णनिर्मुक्तिहेतवे नन्दः प्रीतमना राजन् गा सुवर्णं तदादिशत् यशोधापि महाभागा नष्टलब्धप्रजा सती परेष्वज्याङ्कमारोप्य मुमोच्चाश्रुकलां मुहुः तां रात्रिं तत्र राजेन्द्र शत्रुभ्यां श्रमकर्षिताः ऊषोर्व्रजौकसो गावः काळिन्द्या उपकूलतः तथा शुचिवनोद्भूतो दावाग्निः सर्वतो व्रजं सुप्तं निशीतावृत्य प्रदग्धुम् उपचक्रमे तत उत्थाय सम्भ्रान्ता दह्यमाना व्रजौकसः कृष्णं ययुस्ते शरणं मायामनुजमीश्वरं कृष्ण कृष्ण महाभाग हे रामामृतविक्रम येष घोरतमो वह्निः
तावकान् ग्रसते हि नः सुधुस्तरान्न स्वान् पाहि कालाग्निसुहृदः प्रभो न शक्नुमस्त्वच्चरणं सन्त्यक्तुम् अकुतो भयम् इत्थं स्वजनवैक्लव्यं निरीक्ष्य जगदीश्वरः तमग्निमपि पद्तीव्रम् अनन्तो अनन्तशक्तिदृक् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे दावाग्निमोचनं नाम सप्तदशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ अष्टादशोऽध्यायः। श्रीशुक उवाच अत कृष्णः परिवृतो ज्ञातिभिर्मुदितात्मभिः अनुगीयमानोऽन्यविशद व्रजं गोकुलमण्डितम्। व्रजे विक्रीडधोरेवं गोपालच्छद्ममायया ग्रीष्मो नामर्धुरभवत् नातिप्रियान् शरीरिणां स च बृन्दावनगुणैः वसन्त इव लक्षितः यत्रास्ति भगवान् साक्षात् रामेण सह केशवः यत्र निर्झर निर्ह्राध निवृत्तस्वनजिल्लिकं शश्वतच्चीकरर्जीष द्रुममण्डलमण्डितं सरित्सरः प्रस्रवणोर्मिवायुना कल्गारकञ्चोत्पलरेणुहारिणा न विद्यते यत्र वनौकसान्धवो निदागवह्न्यर्कभवोऽतिशाद्वले अगाधतो यह्रदिनीतडोर्मिभिः द्रवत्पुरिष्याः पुलिनैः समन्ततः न यत्र चण्डांशुकरा विशोल्भनाः भुवोर्रसं शाद्वलितं च गृह्णति वनं कुसुमितं श्रीमन्नदचित्रमृगद्विजं गायन् मयूरभ्रमरं कूजत्कोकिलसारसम् क्रीडिष्यमानस्तत्कृष्णो भगवान् बलसंयुतः वेणुं विरणयन् गोपैः गोधनैः संवृतो विशते प्रवालबर्हस्तबक श्रद्धातु कृतभूषणाः रामकृष्णादयो गोपा नृतोर्युयुदुर्जगुः कृष्णस्य नृत्यतः केचित् जगुः केचिदवादयन् वेणुपाणितले शृङ्गैः प्रशशं सुरतापरे गोपजातिप्रतिच्छन्नो देवा गोपालकृष्णः ईडिरे कृष्णरामौ च नटा इव नटं नृप ब्राह्मणैर्लङ्घनैर्क्षेपैः आस्फोटनविकर्षणैः चिक्रीडतुर्नियुद्धेन काकपक्षधरौ क्वचित् क्वचिन्नृत्यत्सु चान्येषु गायकौ वादकौ स्वयं शशंसतुर्महाराज साधु साध्विति वादिनौ क्वचित् बिल्वैः क्वचित् कुम्भैः क्वचामलकमुष्टिभिः अस्पृश्य नेत्रबन्धाद्यैः क्वचिन्मृगकगेहया क्वचिच्च दर्धुरप्लावैः विविधैरुपहासकैः कदाचित् स्पन्दोलिकया कर्हिचिन्नृपचेष्टया एवं तौ लोकसिद्धाभिः क्रीडाभिश्चेरतुर्वने नद्यद्रिद्रोणिकुञ्जेषु काननेषु सरस्सु च बाहुंश्चारयतोर्गोपैः तद्वने रामकृष्णयोः गोपरूपी प्रलम्बोगाद् असुरस्तज्जिहीर्षया तं विद्वानपि दाशार्हो भगवान् सर्वदर्शनः अन्वमोदत तत्सख्यं
वदं तस्य विचिन्तयन् तत्रोपाहूय गोपालान् कृष्णः प्राह विहारवित् हे गोपा विहरिष्यामो द्वन्द्वीभूय यतायतम् तत्र चक्रुः परिवृडौ गोपा रामजनार्दनौ कृष्णसङ्गट्टिनः केचिद् आसन् रामस्य चापरे आचेरुर्विविधा क्रीडाः वाह्यवाहकलक्षणाः यत्र आरोहन्ति जेतारो वहन्ति च पराजिताः वहन्तो बाह्यमानाश्च चारयन्तश्च गोधनं बाण्डीरकं नाम वटं जग्मुः कृष्णपुरोगमाः रामसङ्गट्टिनो यर्हि श्रीधाम वृषभादयः क्रीडायां जयिनस्तान् ऊः कृष्णादयो नृप उवाह कृष्णो भगवान् श्रीदामानं पराजितः वृषभं भद्रसेनस्तु प्रलम्बो रोहिणीसुतम् अविषह्यं मन्यमानः कृष्णं दानवपुङ्गवः वहन् द्रुततरं प्रागाद् अवरोहनतः परं तमुद्वहन् धरणिधरेन्द्रगौरवं महासुरो विगतरयो निजं वपुः स आस्थितः पुरटपरिच्छदो बभौ तडिद्युमान् उडुपतिवाडिवाम्बुदः निरीक्ष्य तद्वपुरलम् अम्बरे चरत् प्रतीप्तदृक्प्रकुटितटोग्रधंश्रकं ज्वलच्चिकं कटककिरीटकुण्डलद्विषाद्भुतं हलधर ईशदत्रसत् अतागतस्मृतिरभयो रिपुम्बलो विहाय सार्तमिव हरन्तमात्मनः रुषाहनचिरसि दृढेन मुष्टिना सुराधिपो गिरिमिव वज्ररंहसा सागतः सपदि विशीर्णमस्तको मुखाद्वमन् रुधिरमपस्मृतोऽसुरः महारवं यसुरपतत्समीरयन् गिरिर्यथा मघवतायुधाहतः दृष्ट्वा प्रलम्बं निगतं बलेन बलशालिना गोपासु विस्मितासन् साधु साध्वितिवादिनः आशिषोऽभिगृह्णन्तस्तं प्रशशंसुस्तदर्हणं प्रीत्यागतम् इवालिङ्ग्य प्रेमविह्वलचेतसः पापे प्रलम्बे निगते देवाः परमनिर्वृताः अभ्यवर्षन् बलं माल्यैः शशंसुः साधु साध्विति। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे प्रलम्बवतो नाम अष्टादशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीगुरुभ्यो नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ एकोनविंशोऽध्यायः। श्रीशुक उवाच क्रीडासक्तेषु गोपेषु तद्गावो धूरचारिणीः स्वैरं चरन्त्यो विविशुः तृणलोभेन गह्वरम् अजागावो महिष्यश्च निर्विशन्त्यो वनाद्वनम् इषीकाटवीं निर्विविशुः गृह्णन्त्यो दावतर्षिताः ते पश्यन्तः पशून् गोपाः कृष्णरामादयस्तदा जातानुतापान् विदुः विचिन्वन्तो गवां गतिम् तृणैस्तत्कुरदच्चिह्नैः गोष्पदैरङ्कितैर्गवां मार्गम् अन्वगमन् सर्वे नष्टा जीव्या विचेतसः मुञ्जाटव्यां भ्रष्टमार्गं ग्रन्थमानं स्वगोधनं
सम्प्राप्य तृषिता श्रान्ताः ततस्ते सन्न्यवर्तयन् ताहूता भगवता मेघगम्भीरया गिरा स्वनाम्नां निनदं श्रुत्वा प्रतिनीदुः प्रहर्षिताः ततः समन्ताद्वनधूमकेतुः यदृच्छया बोधक्षयकृद्वनौकसां समीरितः सारथिनोल्बणोल्मुखैः विलेलिहानस्थिरजङ्गमान् महान् तमापतन्तं परितोदवाग्निं गोपाश्च गावः प्रसमीक्ष्य भीताः ऊचुश्च कृष्णं सबलं प्रपन्नाः यथा हरिं मृत्युभयार्दिता जनाः कृष्ण कृष्ण महावीर हे रामामितविक्रम दावाग्निना दह्यमानान् प्रपन्नान् त्रातुमर्हतः नूनं त्वद्बान्धवाः कृष्ण न चार्हन्त्यवसीदितुं वयं हि सर्वधर्मज्ञ त्वन्नाथास्त्वत्परायणाः। श्रीशुक उवाच वचो निशम्य कृपणं बन्धूनां भगवान् हरिः निमीलयतमाभैष्ट लोचानानीत्यभाषत ततेति मीलिताक्षेषु भगवान् अग्निमुल्बनं पीत्वा मुखेन तान् कृच्छ्राद् योगाधीशो व्यमोचयत् ततश्च त्याक्षीन्मुन्मील्य पुनर्भाण्डीरमापिताः निशाम्य विस्मितासन् आत्मानं गाश्च मोचिताः कृष्णस्य योगवीर्यं तद् योगमायानुभावितं दावाग्निरात्मनः क्षेमं वीक्ष्यते मीनिरमरं गासन्निवर्त्य सायाग्नि सह रामो जनार्दनः वेणुं विरणयन् गोष्ठम् अगाद्गोपैरभिष्टुतः गोपीनां परमानन्द आसीत् गोविन्ददर्शने क्षणं युगशतं इव यासां येन विना भवते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे दावाग्निपानं नाम एकोनविंशोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।